ओं ह्रीं दुर्गे दुर्गे रक्षण स्वाहा। ओं ह्रीं दुर्गायै नमः, ब्रह्मार्यायै नमः, ह्रीं देव्यै नमः, तं भगवत्यै नमः, जां कन्यकायै नमः। ॐ उत्तिष्ठपुरुषे किं संशे भयं मे तमुपस्थितं यदि शक्यमशक्यं वा तन्मे भगवति शमय स्वाहा। ॐ ह्रीं दुर्गां देवीं शरणमहं प्रपद्ये। ॐ मूलदुर्गायै नमः, ॐ जलदुर्गायै नमः, ॐ अग्निदुर्गायै नमः, ॐ वायुदुर्गायै नमः, ॐ वनदुर्गायै नमः। ॐ प्रार्थनां समर्पयामि। अग्रदुर्गायै नमः, प्रार्थयामि। महामध्ये मध्ये महानैवेद्यं निवेदयामि। ॐ अमृतोपस्तरणसिंहोमि स्वाहा। प्राणोपानव्यानुदानमाय स्वाहा। महानैवेद्यं निवेदयामि। महानैवेद्यं विसर्जयामि। प्रमुखताम्बूलमिदम् ॐ महानैवेद्यं विसर्जयामि। भोगीकृतमायुक्तं नागवल्लेतलैरितं कर्पूरचूर्णं संयुक्तं ताम्बूलं प्रतिष्ठितं प्रमुखताम्बूलं समर्पयामि। सुवर्णपुष्पं समर्पयामि। ॐ श्रीमुण्डिन्यै नमः। महानैवेद्यं विसर्जयामि। ॐ या सुगन्धादिनासादीनमद्वाराखिलेनया दुरादर्शा सर्वसत्योदया सम्याकरीषणे या नित्यवृत्ता सर्वाङ्गे सौन्दर्या।